46 पूर्व पायल। सैतालीस तो पूर्व द्विवचन, अरे मध्यम पुरुष। કેટલે પહોંચ્યા? સર પૂરું થઈ ગયું છું. 147 માં સર આપ ના 147 પણ પૂરું સર. ભવિષ્ય તો ભવિષ્ય હા, 147 માં. બાકી પૂરું, 47મું બાકી પૂરું. બધા સર રૂકો સર ઉપર સર બધા ભેગા લઈ લીધા હતા ને સર અલગ છે. પાક છે સર આમ તો, પણ આ રીતે આવી ગયું ખરું આપણે એક વાર. દ્વિવચન ને બહુવચન છે. અરે હા, પેલું એક વચન છે. કઈ નહીં, એક વાર રિપીટ કરી અને પછી 48 માં જઈએ. સત ચત્વારી સત અધિકમે એક શતમ અભ્યાસ. અન્ય વચન રૂપાણી લિખંતુ. અન્ય વચન ભવિષ્ય કાલે પ્રથમ પુરુષે રૂપાણી. ભવિષ્યતિ, ભવિષ્યતઃ, ભવિષ્યંતિ, બધા જ પ્રથમ પુરુષ. એક વચન, દ્વિવચન, બહુવચન. પ્રથમ ને અન્ય કહી નાખ્યો ને, અન્ય વચન. પાયલ. હા, ભવિષ્યતિ ભવિષ્યતઃ ભવિષ્યંતિ, પઠિષ્યતિ પઠિષ્યતઃ પઠિષ્યંતિ, ચલિષ્યતિ ચલિષ્યતઃ ચલિષ્યંતિ, ધાવિષ્યતિ ધાવિષ્યતઃ ધાવિષ્યંતિ, હસિષ્યતિ હસિષ્યતઃ હસિષ્યંતિ, પતિષ્યતિ પતિષ્યતઃ પતિષ્યંતિ, ખાદિષ્યતિ ખાદિષ્યતઃ ખાદિષ્યંતિ, ગમિષ્યતિ ગમિષ્યતઃ ગમિષ્યંતિ, રોદિષ્યતિ રોદિષ્યતઃ રોદિષ્યંતિ, આરોક્ષ્યતિ આરોક્ષ્યતઃ આરોક્ષ્યંતિ, નર્તિષ્યતિ નર્તિષ્યતઃ નર્તિષ્યંતિ, વદિષ્યતિ વદિષ્યતઃ વદિષ્યંતિ, ભ્રમિષ્યતિ ભ્રમિષ્યતઃ ભ્રમિષ્યંતિ, ગાસ્યતિ ગાસ્યતઃ ગાસ્યંતિ, તરિષ્યતિ તરિષ્યતઃ તરિષ્યંતિ, ચોરયિષ્યતિ ચોરયિષ્યતઃ ચોરયિષ્યંતિ, નેષ્યતિ નેષ્યતઃ નેષ્યંતિ, તાડયિષ્યતિ તાડયિષ્યતઃ તાડયિષ્યંતિ, સ્મરિષ્યતિ સ્મરિષ્યતઃ સ્મરિષ્યંતિ, ગ્રહિષ્યસિ ગ્રહિષ્યતિ ગ્રહિષ્યતઃ ગ્રહિષ્યતિ, ના હા સર. ભવિષ્યતિ ભવિષ્યતઃ ભવિષ્યંતિ, પઠિષ્યતિ પઠિષ્યતઃ પઠિષ્યંતિ, ચલિષ્યતિ ચલિષ્યતઃ ચલિષ્યંતિ, ધાવિષ્યતિ ધાવિષ્યતઃ ધાવિષ્યંતિ, હસિષ્યતિ હસિષ્યતઃ હસિષ્યંતિ, પતિષ્યતિ પતિષ્યતઃ પતિષ્યંતિ, ખાદિષ્યતિ ખાદિષ્યતઃ ખાદિષ્યંતિ, ગમિષ્યતિ ગમિષ્યતઃ ગમિષ્યંતિ, રોદિષ્યતિ રોદિષ્યતઃ રોદિષ્યંતિ, આરોક્ષ્યતિ આરોક્ષ્યતઃ આરોક્ષ્યંતિ, નર્તિ નર્તિષ્યતિ નર્તિ નર્તિષ્યતઃ નર્તિષ્યંતિ, વદિષ્યતિ વદિષ્યતઃ વદિષ્યંતિ, ભ્રમિષ્યતિ ભ્રમિષ્યતઃ ભ્રમિષ્યંતિ, ગાસ્યતિ ગાસ્યતઃ ગાસ્યંતિ, તરિષ્યતિ તરિષ્યતઃ તરિષ્યંતિ, ચોરયિષ્યતિ ચોરયિષ્યતઃ ચોરયિષ્યંતિ, નેષ્યતિ નેષ્યતઃ નેષ્યંતિ, તાડયિષ્યતિ તાડયિષ્યતઃ તાડયિષ્યંતિ, સ્મરિષ્યતિ સ્મરિષ્યતઃ સ્મરિષ્યંતિ, ગ્રહિષ્યતિ ગ્રહિષ્યતઃ ગ્રહિષ્યંતિ, મેલિષ્યતિ મેલિષ્યતઃ મેલિષ્યંતિ. બીના ક્યાં છે? ઘરે? હા સર ઘરે છું. ભલા સર. હા સર ભલાસરા. નેટવર્ક સારું આવે છે, પેલા નતું આવતું છે. હા સર પેલા વરસાદના કારણે. હવે નહીં વરસાદ?
ના સર, દિવસે હોય થોડો થોડો. નરેશ. ભવિષ્યતિ ભવિષ્યતઃ ભવિષ્યંતિ. પઠિષ્યતિ પઠિષ્યતઃ પઠિષ્યંતિ. ચલિષ્યતિ ચલિષ્યતઃ ચલિષ્યંતિ. ધાવિષ્યતિ ધાવિષ્યતઃ ધાવિષ્યંતિ. હસિષ્યતિ હસિષ્યતઃ હસિષ્યંતિ. પતિષ્યતિ પતિષ્યતઃ પતિષ્યંતિ. ખાદિષ્યતિ ખાદિષ્યતઃ ખાદિષ્યંતિ. ગમિષ્યતિ ગમિષ્યતઃ ગમિષ્યંતિ. રોદિષ્યતિ રોદિષ્યતઃ રોદિષ્યંતિ. આરોક્ષતિ આરોક્ષ્યતઃ આરોક્ષ્યંતિ. વદિષ્યતિ વદિષ્યતઃ વદિષ્યંતિ. ભ્રમિષ્યતિ ભ્રમિષ્યતઃ ભ્રમિષ્યંતિ. ગાસ્યતિ ગાસ્યતઃ ગાસ્યંતિ. તરિષ્યતિ તરિષ્યતઃ તરિષ્યંતિ. ચોળયિષ્યતિ ચોળિષ્યતઃ ચોળયિષ્યંતિ. નેષ્યતિ નેષ્યતઃ નેષ્યંતિ. તાડિષ્યતિ તાડિષ્યતઃ તાડિષ્યંતિ. સ્મરિષ્યતિ સ્મરિષ્યતઃ સ્મરિષ્યંતિ. ગ્રહિષ્યતિ ગ્રહિષ્યતઃ ગ્રહિષ્યંતિ. મેલિષ્યતિ મેલિષ્યતઃ મેલિષ્યંતિ. આરોક્ષતિ એટલે સાહેબ આરોક્ષતિ આરોહણ કરવું, ચડવું. હા ચડવું ચડવું. આરોહતિનું જિગીસા. જી ગુરુજી. ભવિષ્યતિ ભવિષ્યતઃ ભવિષ્યંતિ. પઠિષ્યતિ પઠિષ્યતઃ પઠિષ્યંતિ. ચલિષ્યતિ ચલિષ્યતઃ ચલિષ્યંતિ. ધાવિષ્યતિ ધાવિષ્યતઃ ધાવિષ્યંતિ. હસિષ્યતિ હસિષ્યતઃ હસિષ્યંતિ. પતિષ્યતિ પતિષ્યતઃ પતિષ્યંતિ. ખાદિષ્યતિ ખાદિષ્યતઃ ખાદિષ્યંતિ. ગમિષ્યતિ ગમિષ્યતઃ ગમિષ્યંતિ. રુદિષ્યતિ રુદિષ્યતઃ રુદિષ્યંતિ. આરોક્ષ્યતિ આરોક્ષ્યતઃ આરોક્ષ્યંતિ. નર્તિષ્યતિ નર્તિષ્યતઃ નર્તિષ્ય નર્તિ. પલક. ભવિષ્ય ભવિષ્યતિ પઠિષ્યત ચલિષ્યતિ ચલિષ્યતઃ ધાવિષ્યતિ ધાવિષ્યતઃ ધાવિષ્યંતિ. હસિષ્યતિ હસિષ્યતઃ હસિષ્યંતિ. પતિષ્યતઃ પતિષ્યંતિ. ખાદિષ્યતિ ખાદિષ્યતઃ ખાદિષ્યંતિ. ગમિષ્યતિષ્યતઃ ગમિષ્યંતિ. આરોક્ષતિ આરોક્ષ્યંતિ. નર્તિષ્યતિ નર્તિષ્યતઃ નર્તિષ્યંતિ. વદિષ્યતિ વદિષ્યતઃ વદિષ્યંતિ. ગમિષ્યતિ ગમિષ્યતઃ ભ્રમિષ્યંતિ. ગાસ્યતિ ગાસ્યતઃ ગાસ્યંતિ. તરિષ્યતિ તરિષ્યતઃ તરિષ્યંતિ. ચોરયિષ્યતિ ચોરયિષ્યંતિ. નેષ્યતિ નેષ્યતઃ નેષ્યંતિ. તાડયિષ્યતઃ તાડયિષ્યંતિ. સ્મરિષ્યતિ સ્મરિષ્યતઃ સ્મરિષ્યંતિ. ગ્રહિષ્યતિ ગ્રહિષ્યતઃ ગ્રહિષ્યંતિ. મેલિષ્યતિ મેલિષ્યતઃ મેલિષ્યંતિ. ભવિષ્યતિ ભવિષ્યતઃ ભવિષ્યંતિ. પઠિષ્યતિ પઠિષ્યતઃ પઠિષ્યંતિ. ચલિષ્યતિ ચલિષ્યતઃ ચલિષ્યંતિ. ધાવિષ્યતિ ધાવિષ્યંતિ ધાવિષ્યતઃ ધાવિષ્યતિ ભવિષ્યતઃ ધાવિષ્યંતિ. હસિષ્યતિ હસિષ્યતઃ હસિષ્યંતિ. પતિષ્યતિ પતિષ્યતઃ પતિષ્યંતિ. ખાદિષ્યતિ ખાદિષ્યતઃ ખાદિષ્યંતિ. ગમિષ્યતિ ગમિષ્યતઃ ગમિષ્યંતિ.
रोदयिष्यति रोदयिष्यतः रोदयिष्यन्ति आरक्षति आरक्षतः आरक्षन्ति नर्तिष्यति नर्तिष्यतः नर्तिष्यन्ति वदिष्यति वदिष्यतः वदिष्यन्ति भ्रमिष्यति भ्रमिष्यतः भ्रमिष्यन्ति गास्यति गास्यतः गास्यन्ति तरिष्यति तरिष्यतः तरिष्यन्ति चोरयिष्यति चोरयिष्यतः चोरयिष्यन्ति नेष्यति नेष्यतः नेष्यन्ति ताडयिष्यति ताडयिष्यतः ताडयिष्यन्ति स्मरिष्यति स्मरिष्यतः स्मरिष्यन्ति ग्रहिष्यति ग्रहिष्यतः ग्रहिष्यन्ति मेलिष्यति मेलिष्यतः मेलिष्यन् मेलिष्यतः मेलिष्यन्ति। गुरुजी अहम वदामि वदिष्यति वदिष्यतः वदिष्यन्ति भ्रमिष्यति भ्रमिष्यतः भ्रमिष्यन्ति गास्यति गास्यतः गास्यन्ति तरिष्यति तरिष्यतः तरिष्यन्ति चोरयिष्यति चोरयिष्यतः चोरयिष्यन्ति नेष्यति नेष्यतः नेष्यन्ति ताडयिष्यति ताडयिष्यतः ताडयिष्यन्ति स्मरिष्यति स्मरिष्यतः स्मरिष्यन्ति ग्रहिष्यति ग्रहिष्यतः ग्रहिष्यन्ति मेलिष्यति मेलिष्यतः मेलिष्यन्ति। पायल मध्यम पुरुष। भविष्यसि भविष्यतः भविष्यतः पठिष्यसि पठिष्यसि चलिष्यतः चलिष्यतः धाविष्यसि हसिष्यसि हसिष्यतः हसिष्यतः पतिष्यतः पतिष्यतः खादिष्यसि खादिष्यतः खादिष्यतः गमिष्यसि गमिष्यतः गमिष्यतः रोदिष्यसि रोदिष्यतः रोदिष्यतः आरोक्ष्यसि आरोक्ष्यतः आरोक्ष्यतः नर्तिष्यसि नर्तिष्यतः नर्तिष्यतः वदिष्यसि गास्यसि गास्यतः गास्यतः तरिष्यसि तरिष्यतः तरिष्यतः चोरयिष्यसि चोरयिष्यतः चोरयिष्यतः नेष्यसि नेष्यतः नेष्यतः ताडयिष्यसि। हाँ सर। भविष्यसि भविष्यतः भविष्यतः पठिष्यसि पठिष्यतः पठिष्यतः चलिष्यसि चलिष्यतः चलिष्यतः धाविष्यसि धाविष्यतः धाविष्यतः हसिष्यसि हसिष्यतः हसिष्यतः पतिष्यसि पतिष्यतः पतिष्यतः खादिष्यसि खादिष्यतः खादिष्यतः गमिष्यसि गमिष्यतः गमिष्यतः रोदिष्यसि रोदिष्यतः रोदिष्यतः आरोक्ष्यसि आरोक्ष्यतः आरोक्ष्यतः नर्तिष्यसि नर्तिष्यतः नर्तिष्यतः वदिष्यसि वदिष्यतः वदिष्यतः भ्रमिष्यसि भ्रमिष्यतः भ्रमिष्यतः गास्यसि गास्यतः गास्यतः तरिष्यसि तरिष्यतः तरिष्यतः चोरयिष्यसि चोरयिष्यतः चोरयिष्यतः नेष्यसि नेष्यतः नेष्यतः ताडयिष्यसि ताडयिष्यतः ताडयिष्यतः स्मरयिष्यसि स्मरयिष्यतः स्मरयिष्यतः ग्रहिष्यसि ग्रहिष्यतः ग्रहिष्यतः मेलिष्यसि मेलिष्यतः मेलिष्यतः। पलक। भविष्यसि भविष्यतः भविष्यतः पठिष्यसि पठिष्यतः पठिष्यतः चलिष्यसि चलिष्यतः चलिष्यसि यतः
पतिष्यति ना पतिष्यसि यथः यथः खादिष्यसि यथः खादिष्यसि। नरेश भविष्यसि भविष्यतः भविष्यथ पठिष्यसि पठिष्यथः पठिष्यथ चलिष्यसि चलिष्यथः चलिष्यथ धाविष्यसि धाविष्यथः धाविष्यथ हसिष्यसि हसिष्यथः हसिष्यथ पतिष्यसि पतिष्यथः पतिष्यथ खादिष्यसि खादिष्यथः खादिष्यथ गमिष्यसि गमिष्यथः गमिष्यथ रोदिष्यसि रोदिष्यथः रोदिष्यथ आरोक्षसि आरोक्षथः आरोक्षथ नर्तिष्यसि नर्तिष्यथः नर्तिष्यथ वदिष्यसि वदिष्यथः वदिष्यथ गमिष्यसि गमिष्यथः गमिष्यथ गास्यसि गास्यथः गास्यथ तरिष्यसि तरिष्यथः तरिष्यथ चोरिष्यसि चोरिष्यथः चोरिष्यथ नेष्यसि नेष्यथः नेष्यथ ताडिष्यसि ताडिष्यथः ताडिष्यथ स्मरिष्यसि स्मरिष्यथः स्मरिष्यथ ग्रहिष्यसि ग्रहिष्यथः ग्रहिष्यथ मिलिष्यसि मिलिष्यथः मिलिष्यथ। भविष्यसि भविष्यथः भविष्य भविष्यसि भविष्यथः भविष्यन् भविष्यथ पठिष्यसि पठिष्यथः पठिष्यथ पठिष चलिष्यसि चलिष्यथः चलिष्यथ धाविष्यसि धाविष्यथः धाविष्यथ हसिष्यसि हसिष्यथः हसिष्यथ पतिष्यसि पतिष्यथः पतिष्यथ खादिष्यसि खादिष्यथः खादिष्यथ गमिष्यसि गमिष्यथः गमिष्यथ रोदिष्यसि रोदिष्यथः रोदिष्यथ आरोक्षसि आरोक्षतः आरोक्षथ नर्तिष्यसि नर्तिष्यथः नर्तिष्यथ वदिष्यसि वदिष्यथः वदिष्यथ भ्रमिष्यसि भ्रमिष्यथः भ्रमिष्यथ गमिष्यसि गमिष्यथः गमिष्यथ तरिष्यसि तरिष्यथः तरिष्यथ चोरिष्यसि चोरिष्यथः चोरिष्यथ नेष्यसि नेष्यथः नेष्यथ ताडिष्यसि ताडिष्यथः ताडिष्यथ स्मरिष्यसि स्मरिष्यथः स्मरिष्यथ ग्रहिष्यसि ग्रहिष्यथः ग्रहिष्यथ मेलिष्यसि मेलिष्यथः मेलिष्यथ। जी गुरुजी भविष्यसि भविष्यथः भविष्यथ पठिष्यसि पठिष्यथः पठिष्यथ चलिष्यसि चलिष्यथः चलिष्यथ धाविष्यसि धाविष्यथः धाविष्यथ हसिष्यसि हसिष्यथः हसिष्यथ पतिष्यसि पतिष्यथः पतिष्यथ खादिष्यसि खादिष्यथः खादिष्यथ गमिष्यसि गमिष्यथः गमिष्यथ रोदिष्यसि रोदिष्यथः रोदिष्यथ आरोक्ष्यसि आरोक्षथः आरोक्षथः नहीं आरोक्षथ नर्तिष्यसि नर्तिष्यथः नर्तिष्यथ वदिष्यसि वदिष्यथः वदिष्यथ भ्रमिष्यसि भ्रमिष्यथः भ्रमिष्यथ गास्यसि गास्यथः गास्यथ तरिष्यसि तरिष्यथः तरिष्यथ चोरिष्यसि चोरिष्यथः चोरिष्यथ नेष्यसि नेष्यथः नेष्यथ ताडिष्यसि
उत्तम पुरुष। हाँ सर, भविष्यामि भविष्यावह भविष्यामः, पठिष्यामि पठिष्यावह पठिष्यामः, चलिष्यामि चलिष्यावह चलिष्यामः, धाविष्यामि धाविष्यावह धाविष्यामः, हसिष्यामि हसिष्यावह हसिष्यामः, पतिष्यामि पतिष्यावह पतिष्यामः, खादिष्यामि खादिष्यावह खादिष्यामः, गमिष्यामि गमिष्यावह गमिष्यामः, रोदिष्यामि रोदिष्यावह रोदिष्यामः, आरोक्ष्यामि आरोक्ष्यावह आरोक्ष्यामः, नर्तिष्यामि नर्तिष्यावह नर्तिष्यामः, वदिष्यामि वदिष्यावह वदिष्यामः, भ्रमिष्यामि भ्रमिष्यावह भ्रमिष्यामः, गास्यामि गास्यावह गास्यामः, तरिष्यामि तरिष्यावह तरिष्यामः, चोरयिष्यामि चोरयिष्यावह चोरयिष्यामः, नेष्यामि नेष्यावह नेष्यामः, ताडयिष्यामि ताडयिष्यावह ताडयिष्यामः, स्मरिष्यामि स्मरिष्यावह स्मरिष्यामः, ग्रहिष्यामि ग्रहिष्यावह ग्रहिष्यामः, मेलिष्यामि मेलिष्यावह मेलिष्यामः। नरेश। भविष्यामि भविष्यावह भविष्यामः, पठिष्यामि पठिष्यावह पठिष्यामः, चलिष्यामि चलिष्यावह चलिष्यामः, धाविष्यामि धाविष्यावह धाविष्यामः, हसिष्यामि हसिष्यावह हसिष्यामः, पतिष्यामि पतिष्यावह पतिष्यामः, खादिष्यामि खादिष्यावह खादिष्यामः, गमिष्यामि गमिष्यावह गमिष्यामः, रोदिष्यामि रोदिष्यावह रोदिष्यामः, आरोक्ष्यामि आरोक्ष्यावह आरोक्ष्यामः, नर्तिष्यामि नर्तिष्यावह नर्तिष्यामः, वदिष्यामि वदिष्यावह वदिष्यामः, गमिष्यामि गमिष्यावह गमिष्यामः, गास्यामि गास्यावह गास्यामः, तरिष्यामि तरिष्यावह तरिष्यामः, चोरयिष्यामि चोरयिष्यावह चोरयिष्यावह मह, नेष्यामि नेष्यावह नेष्यामः, ताडयिष्यामि ताडयिष्यावह ताडयिष्यामः, स्मरिष्यामि स्मरिष्यावह स्मरिष्यामः, ग्रहिष्यामि ग्रहिष्यावह ग्रहिष्यामः, मेलिष्यामि मेलिष्यावह मेलिष्यामः। अति भविष्यामि भविष्याम अरे भविष्यामि भविष्यावह भविष्यामः, पठिष्यामि पठिष्यावह पठिष्यामः, चलिष्यामि चलिष्यामः चलिष्यावह चलिष्यामः, धाविष्यामि धाविष्यावह धाविष्यामः, हसिष्यामि हसिष्यावह हसिष्यामः, पतिष्यामि पतिष्यावह पतिष्यामः, खादिष्यामि खादिष्यावह खादिष्यामः, गमिष्यामि गमिष्यावह गमिष्यामः, रोदिष्यामि रोदिष्यावह रोदिष्यामि अरे रोदिष्यामः, आरोहिष्यामि आरोहिष्यावह वह आरोहिष्यामः, नर्ष्यामि नर्ष्यावह नर्ष्यामः, वदिष्यामि वदिष्यावह वदिष्यामः, भ्रमिष्यामि भ्रमिष्यावह भ्रमिष्यामः, गायिष्यामि गायिष्यावह गायिष्यामः, तरिष्यामि तरिष्यावह तरिष्यामः, चोरयिष्यामि चोरयिष्यावह चोरयिष्यामः, नेष्यामि नेष्यावह नेष्यामः,
ताड़िष्यामि ताड़िष्यावः ताड़िष्यामः स्मरिष्यामि स्मरिष्यावः स्मरिष्यामः ग्रहीष्यामि ग्रहीष्यावः ग्रहीष्यामः मेलिष्यामि मेलिष्यावः मेलिष्यामः। जी की साहब। जी गुरु जी। भविष्यामि भविष्यावः भविष्यामः पठिष्यामि पठिष्यावः पठिष्यामः चलिष्यामि चलिष्यावः चलिष्यामः धाविष्यामि धाविष्यावः धाविष्यामः हसिष्यामि हसिष्यामि हसिष्यावः हसिष्यामः पतिष्यामि पतिष्यावः पतिष्यामः खादिष्यामि खादिष्यावः खादिष्यामः गमिष्यामि गमिष्यावः गमिष्यामः रुदिष्यामि रुदिष्यावः रुदिष्यामः आरोक्ष्यामि आरोक्ष्यावः आरोक्ष्यामः नर्ति नर सराम नर नर्तिष्यामि हाँ हाँ नर्तिष्यावः नर्तिष्यामः वदिष्यामि वदिष्यावः वदिष्यामः भ्रमिष्यामि भ्रमिष्यावः भ्रमिष्यामः गास्यामि गास्यावः गास्यामः तरिष्यामि तरिष्यावः तरिष्यामः चोरिष्यामि चोरिष्यावः चोरिष्यामः निष्यामि निष्यावः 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 निष्यामः ताडयिष्यामि ताडयिष्यावः ताडयिष्यामः स्मरिष्यामि सरिष्यामः स्मरिष्यावः नहीं स्मरिष्यामि स्मरिष्यावः स्मरिष्यामः ग्रहीष्यामि ग्रहीष्यावः ग्रहीष्यामः मिलिष्यामि मिलिष्यामः मिलिष्या मिलिष्यावः मिलिष्या अभ्यास अष्टचत्वारिंशत् अधिकम् एकशतम् त्रिषु पुरुषेषु पठ धातोः भविष्यकाल रूप लेखनम् अधोलिखितानि वाक्यानि पठक्रियायाः भविष्यकालस्य उचितेन रूपेण पूरयन्तु वदन्तु लिखन्तु। अधोलिखित वाक्यों की पूर्ति पठक्रिया के भविष्यकाल के उचित रूप से कीजिए। पठिष्यति पठिष्यतः पठिष्यन्ति पठिष्यसि पठिष्यतः पठिष्यथ पठिष्यामि पठिष्यावः पठिष्यामः उदाहरणम् अहं पठिष्यामि भवान् पठिष्यति ते छात्रे पठिष्यतः विना हाँ सर अहं पठिष्यामि भवान् पठिष्यति ते छात्रे पठिष्यतः सुशीलः पठिष्यति भवती पठिष्यति भवन्तौ पठिष्यतः भवत्यः पठिष्यन्ति भवन्तः पठिष्यन्ति यूयं पठिष्यथ वयं पठिष्यामः भवत्यौ पठिष्यतः त्वं पठिष्यसि युवां पठिष्यथ आवां पठिष्यावः। नरेश अहम पठिष्यामि भवान् पठिष्यति ते पठिष्यन्ति सुशीलः पठिष्यति ते छात्रे द्विवचने ते छात्रे पठिष्यन्ति द्विवचन द्विवचन हाँ ते छात्रौ पठिष्यतः ते छात्रे पठिष्यतः सुशीलः पठिष्यति भवती पठिष्यति भवन्तौ पठिष्यतः भवत्यः पठिष्यन्ति भवन्तः पठिष्यन्ति
यूयम पठिष्यथ वयम पठिष्यामः भवत्यौ पठिष्यतः त्वं पठिष्यसि युवां पठिष्यथः आवां पठिष्याव आवाम वह पठिष्यावः पाटी हाँ अहम पठिष्यामि भवान पठिष्यसि भवान पठिष्यति ते छात्रे पठिष्यतः सुशीलः पठिष्यति भवती पठिष्यत् भवती पठिष्यति भवन्तौ पठिष्यन्तः भवत्यः पठिष्यन्ति भवन्तः भवन्तौ पठिष्यतः भवत्यः पठिष्यन्ति भवन्तः पठिष्यन्तः शान्ति बहुवचन सन्ति यूयं यूयं पठिष्यन्ति यूयं पठिष्यन्ति मध्यम पुरुष बहुवचन हत्तु पठिष्यन्ति पठिष्यत हा पठिष्यथ वयं पठिष्याव वयम वयं पठिष्यामः पठिष्यामः बरोबर से भवत्यौ पठिष्यतः त्वं पठिष्यसि युवां पठिष्यथः आवां पठिष्यावः जी गुरुजी अहम पठिष्यामि भवान पठिष्यति ते छात्रे पठिष्यतः सुशीलः पठिष्यति भवती पठिष्यति भवन्तौ पठिष्यतः भवत्यः पठिष्यन्ति भवन्तः पठिष्यन्ति सराम बरोबर है बरोबर अच्छा यूयम पठिष्या वह नहीं यूयम पठिस यूयम पठिस वयम पठिष्या मह भवत्यौ पठिष्यतः त्वं पठिष्यसि युवां पठिष्यथः आवां पठिष्या वह अभ्यासः नवचत्वारिंशत् अधिकम् एकशतं वर्तमानकालतः भविष्यकालरूपेषु परिवर्तनं भविष्यकालरूपाणि उदाहरणं पिबति पश्यति वदामि वदिष्यति चलसि अरे वदामि वदिष्यामि चलसि चलिष्यसि वदतः वदिष्यतः पिना हाँ सर पिबति पास्यति वदामि वदिष्यामि चलसि चलिष्यसि वदतः वदिष्यतः लिखन्ति लेखिष्यन्ति आरोहन्ति आरुक्षति नु आरुक्षन्ति हाँ सर आरोहन्ति आरुक्षन्ति पृच्छसि तु प्रक्ष्यसि पाठयति पाठयिष्यति भ्रमथः भ्रमिष्यथः कुरुथः करिष्यथः त्यजसि त्यक्ष्यसि भवामि भविष्यामि
पिबथ पास्यथ विकसतः विकसिष्यतः एमच से सर विकसिष्यतः प्रक्षालयति प्रक्षालयिष्यति दर्शयामि दर्शयिष्यामि प्रहरथ तो प्रहरथ प्रहरिष्यथ प्रहरिष्यथ नृत्यामः तो नर्तिष्यामः स्मरति स्मरिष्यति उत्तिष्ठावः उत्थास्यावः उपदिशति उपदेक्ष्यति कुरुतः करिष्यतः पतन्ति पतिष्यन्ति तोलयामः तोलयिष्यामः धावतः धाविष्यतः धरन्ति धरिष्यन्ति पश्यावः द्रक्ष्यावः चोरयसि चोरयिष्यसि निन्दसि निन्दिष्यसि मिलतः मेलिष्यतः ज्वालयतः ज्वालयिष्यतः नयथः नेष्यथः खादथः खादिष्यथः हसामि हसिष्यामि ताडयथ ताडयिष्यथ यच्छन्ति उदास्यन्ति उपविशावः उपवेक्ष्यावः प्रक्षालयति प्रक्षालयिष्यति नमथः नमिष्यथः ने हाँ नमिष्यथः था सर ने 39 नश्यति से नश्यति बने ने ओगन पचास माँ कई बात तू नमति ना नमथः नंस्था नंस्यथः नंस्यथः हाँ सर प्रेषयति प्रेषयिष्यति नमथः तु नंस्यथः नंस्यथः हाँ एक बार दृष्टिं करिष्यामः वदिष्यामि चलिष्यसि वदिष्यतः लेखिष्यन्ति आरोक्षन्ति प्रक्षसि पाठयिष्यति भ्रमिष्यतः करिष्यतः त्यक्ष्यसि भविष्यामि पास्यथ विकसिष्यतः प्रक्षालयिष्यति दर्शयिष्यामि प्रहरिष्यथ नर्तिष्यामः स्मरिष्यति उत्थास्यावः उपदेक्षति करिष्यतः पतिष्यन्ति तोलयिष्यामः धाविष्यतः धरिष्यन्ति द्रक्ष्यावः चोरयिष्यसि निन्दिष्यसि मेलिष्यतः ज्वालयिष्यतः नेष्यथः खादिष्यथः हसिष्यामि ताडयिष्यथः दास्यन्ति उपवेक्ष्यावः उपवेक्ष्यावः प्रक्षालयिष्यति नंस्यथः प्रेषयिष्यति एवं प्रकारेण नरेश पिबति पाश्यति वदामि वदिष्यामि चलसि चलिष्यसि वदतः वदिष्यतः लिखन्ति लिखिष्यन्ति आरोहन्ति आरोक्षन्ति आरोक्षन्ति पृच्छसि पृष्टन्ति रक्षसि पाठयति पाठयन्ति पाठिष्यन्ति भ्रमथः भ्रमिष्यथः
कुरुथः करोष कुरुष्यथः करोषिथः जाए दश दश करिष्यथः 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 बराबर त्यजसि यजसि तक्षसि त्यक्षसि त्यक्षसि भवामि भविष्य भविष्यामि पिबथ पिबि पिबिष्यथ पास्यथ पास्यथ विकसतः विकसिष्यति विकस्य अरे विकसिष्यतः विकसिष्यतः चौदह प्रक्ष चौदह विकसिष्यतः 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 प्रक्षालयति प्रक्षालयन्ति प्रक्षालयिष्यति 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 दर्शयामि द्रक्षामि द्रक्षामि प्रहरथः प्रहरिष्यथः प्रहरिष्यथ नृत्यामः नर्तिष्यामः स्मरति स्मरिष्यति उत्तिष्ठावः उत्सास्यावः उत्थास्यावः उत्थास्यावः उपदिशति उपदेक्षति उरुतः करुष्यति करुष्यति करुष्यतः करिष्यतः पतन्ति पतिष्यन्ति तोलयामः तोलयाश्यमः तोलयिष्यामः तोलयिष्यामः धावतः धाविष्यामः धाविष्यतः धरन्ति धरन्ति धरिष्यन्ति पश्यावः प्रक्षावः चोरयसि प्रक्षावः सत्यावीस द्रक्ष्यावः द्रक्ष्यावः क्षवर्दोष द्रक्ष्यावः द्रक्ष्यावः चोरयसि चोरयिष्यसि चोरयसि चोरयिष्यसि निन्दसि निन्दस्यसि मिलतः मिलिष्यतः ज्वालयतः ज्वालिष्यतः नयथः निश्यथः खादथः खादिष्यथः हसामि हसिष्यामि ताडयथः ताडिष्यथ यच्छन्ति दास्यन्ति उपविशावः उपविशावः षाडत्रिश उपवेक्षावः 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 प्रक्षालयति प्रक्षालयिष्यति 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 नमाथः नमिष्यथः प्रेषयथः निष्यथः नंस्यथः नंस्यथः नौपर अनुस्वार प्रेषयति प्रेक्षस्ति प्रेक्षति प्रेषयिष्यति प्रेषयिष्यति जिगीसा जी गुरुजी उत्तरं दृष्ट्वा उत्तरं हाँ बोलो आरु मतलब वदिष्यामि प्रथमं शृणोतु अहं किं कथिष्यामि जी कथयामि जी गुरुजी उत्तरं दृष्ट्वा वर्तमाने अनन्तरं
भविष्यकाल। यथा वदामि वदिष्यामि। जी गुरुजी। चलसि चलिष्यसि। वदामि वदिष्यामि चलिष्यसि चलिष्यामि वदिष्य वदिष्य वदिष्यामि वदिष्य। क्यों फंसे सर? वदिष्य चार वदतः वदतः वदिष्यतः वदिष्यतः लिखन्ति लिखन्ति लिखिष्यन्ति लिखिष्यन्ति आरोहन्ति आरोहन् आरो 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 आरोहन् आरुक्ष्यन्ति आरुक्ष्यन्ति पुष्य पुच्छ प्रक्षसि। सात प्रक्षसि। पाठयति पाठयिष्यति। भ्रमथः भ्रमिष्यथः। भ्रमिष्यतः कुरुथः कुरुस् करिष्यथः करिष्यथः। जी। अग्रे त्यजसि त्यक्षसि तक्षसि भवामि भविष्यामि भविष्यामि भविष्याम भविष्यन्ति पिबत पास्यथ पास्यथ विकसत विकसिष्यतः प्रक्षालयति प्रक्षालय प्रक्षालयिष्यति। दर्शयामि दर्श सोल दर्शयिष्यामि दर्शयिष्यामि। दर्शयिष्यामि प्रहरथ पाश्यथ प्रहरिष्यथ। सप्त प्रहरिष्यथ। नृत्यामः नर्तिष्यामः नृत्यामः स्मरति स्मरिष्यति स्मरिष्यन्ति हा स्मरिष्यति उत्तिष्ठावः उत्थास्यावः उत्थास्यावः उपदिशति उपदेक्षति कुरुतः करिष्यतः पतन सर पतन्ति लक्ष्मी पतिष्यन्ति तोलयामः तोलयिष्यामः धावतः धारिष्यन्ति सर एवं आवश्यक धाविष्यतः धाविष्यतः तन्थः धाविष्यतः धरन्ति दर्शयन्ति पश्यावः दृश्यावः चोर चोरयिष्यति निन्दसि निन्दिष्यसि मिलतः मिलिष्यथ मिलिष्यथ ज्वालयतः ज्वालयिष्यथः नयथः नय नयतः नेष्यतः खादथः खादिष्यथः हसामि हसिष्यामि हसिष्यामि ताडयथः
तारयिष्यथ तारयथ यच्छन्ति यच्छन्ति द्रास्यन्ति यच्छन्ति उपविशावः उपवेक्षावः उपवेक्षावः प्रक्षालयति तो सर करिष्यति प्रक्षालय प्रक्षालयन्ति नमतः तो निश्यतः प्रेषयति तो नश्यतः नश्यतः हाँ नमस्यतः नमतः तो नश्यतः प्रेषयति तो प्रेषयिष्यति प्रेषयिष्यति पाटे पिबति पास्यति वदामि वदिष्यति वदिष्यामि वदिष्यामि चलसि चलिष्यसि चलिष्यसि बरोबर न वदति वदिष्यतः लिखन्ति लेखिष्यन्ति आरोहन्ति आरोक्षन्ति पृच्छसि प्रक्षसि पाठयति पाठयति पाठिष्यसि पाठिष्यति पाठिष्यति पाठयिष्यति पाठयिष्यति भ्रमतः भ्रमिष्यतः कुरुतः करिष्यतः करिष्यतः त्यजसि त्यक्षतः त्यक्षसि तक्षसि बरोबर भवामि भविष्यामि भविष्यामि पिबतः पाश्यथ विकसिष्यतः प्रक्षालयति प्रक्षालयिष्यति दर्शयामि दर्शयिष्यति दर्शयिष्यामि आमने प्रहरथः प्रहरथ अनुमतिः सुखाय प्रहरिष्यामि प्रहरिष्यथ नृत्यामः नर्तिष्यामः आगोपरि जति स्मरति स्मरिष्यति स्मरिष्यति उत्तिष्ठावः उत्थास्यावः उत्थास्यावः पण उपरि जति जरूरी नहीं उपदिशति उपदेक्षति उपदेक्षति कुरुतः करिष्यतः पतन्ति पतिष्यन्ति तोलयामः तोलयिष्यामः धावतः धावयिष्यतः धरिष्यतः धरन्ति धरिष्यन्ति धरिष्यन्ति स्यावः द्रक्षावः चोरयसि चोरयिष्यसि चोरयिष्यसि निन्दसि निन्दि नस्य नन्दस्य निन्दिष्यसि निन्दिष्यसि अन्ते निन्दिष्यसि प्रणयतु हा मिलतः मेलिष्यतः हा ज्वालयतः ज्वालयिष्यतः नयतः नेष्यतः निश्यतः खादतः खादिष्यतः खादिष्यतः हसामि हसिष्यामि ताडयतः आगे ताडयिष्यतः यच्छन्ति दास्यन्ति दास्यन्ति उपविशावः उपवेष्टा उपविश्यावः उपवेक्षावः प्रक्षालयति प्रक्षालयिष्यति प्रक्षालयिष्यति अतः अया उपरि नहीं जाता 45
नमथः नश्यथः नेष्यथः प्रेषयति प्रेषिष्यतः प्रेषयिष्यन्ति। प्रदर्शनं प्रेषयिष्यन्ति। करोतु सर्वे। नरेश नरेशः भविष्य काल जे छे लूट लकार अने आगळ जई गया वत वती वान वत नपुंसकलिंग वान पुल्लिंग अने वती ये वास्तवमां कृदंत छे અને ભૂત કૃદંત છે। ભૂત કૃદંત ભૂત કૃદંતમાં બે છે, કર્મણી ભૂત કૃદંત અને કર્તરી ભૂત કૃદંત। એમાં કર્તરી ભૂત કૃદંતના રૂપો આપણે જોઈ ગયા, જે અર્થ ભૂતકાળ જ થાય છે, અને કર્તરી અને કર્મણી ભૂત કૃદંત ખાલી ત છે, ત ક અડધો ને ત, પણ ઇતકરણ કરતા ત રહેશે। તો ત્રણેય લિંગોમાં પઠિતઃ પુલ્લિંગ, પઠિતા સ્ત્રીલિંગ અને પઠિત પાઠિત પઠિત નહીં પણ પાઠિત નપુંસકલિંગ। તો સૂત્ર એક આવશે તવતુ નિષ્ઠા, આવું સૂત્ર છે તવતુ નિષ્ઠા। એ કર્મણી ભૂતકૃદંત અને કર્તરી ભૂતકૃદંત આપણી ગુજરાતી ભાષામાં। હવે ભવિષ્યકાળ આ કેકતાવતું જે છે એ ડાયરેક્ટ જોતા પહેલા 80 પાનાનું એક ઈડાગમ પ્રકરણ આવે છે, ઈડાગમ પ્રકરણ આવે છે, અને એ ઈડાગમ પ્રકરણ ઈટનો આગમ ક્લિયર થાય તો આ રૂપો ક્લિયર થાય એમ છે। બાકી અઘરા છે, જોઈએ એટલા સહેલા નથી, એ અષ્ટાધ્યાયમાં ખાસા પાછળ છે। ઈડાગમ ઈટનો આગમ 80 પાનાનું એક પ્રકરણ છે, કયા ધાતુને ઈટનો આગમ જેને સેટ કહીએ છીએ નથી થતો, અનિટ કહીએ છીએ અથવામાં થાય વેટ કહીએ છીએ, તો એ આખી વસ્તુ જે છે એ ઈડાગમ જાણીશું તો આમાં મજા આવશે, થશે બધું। પણ અત્યારે તો આપણે ડાયરેક્ટ પ્રેક્ટિસ કરી રહ્યા છીએ, બરાબર છે? તરહી વિરામ, શુભરાત્રિ। શુભરાત્રિ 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 શુભરાત્રિ।